शुरू करो शुरू करो। ओम नमो भगवते वासुदेवाय। अथ षष्ठ अध्याय आत्मसंयम योग। श्री भगवानुवाच अनाश्रित कर्मफलं कर्जं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न च यः यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव। न च सन्न्यस्तसङ्कल्पो योगी भवति कश्चन। आरुरुक्षरमुखेर्योगं कर्मकारणमुच्यते। योगारूढस्य तस्यैव समकारणमुच्यते। यदा हीनेन्द्रियार्थेषु न कर्मस्वानुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते। उत्तरेदत्मनत्मानं नत्मानमवसादयेत्। आत्मैवच्छत् मनोबन्धु आत्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मानस्तशत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मानः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानः। ज्ञानविज्ञानदीप्तात्मा कूटस्थ विजितेन्द्रियः। युक्तैतुच्यते योगी समलोष्ठस्मकाञ्चनः। सुहृन्मित्रार्जुदासीनम् अर्थस्थत्वेषु बन्धुषु